वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला कृते सर्वेभ्यः सर्वाभ्यः स्वागतं सुस्वागतं च व्याहरामि। इदं प्रथमं पत्रं भवति। विषय भवति लघुशब्देन्दुशेखर ग्रन्थस्य संज्ञा प्रकरणम्। अत्र आदौ लघुशब्देन्दुशेखर ग्रन्थस्य मंगलाचरणं वर्तते। तस्य मंगलाचरणस्य व्याख्यानं भविष्यति। अस्य पाठस्य मुख्यांशाः भवन्ति इत्थं सिद्धान्तकौमुदी ग्रन्थस्य मंगलाचरणम्, अन्वयप्रकारः, मुनित्रयम् इत्यत्र द्वितीया विभक्तेः साधुत्व प्रतिपादनम्, परिभाव्य पदस्य अर्थनिर्णयः, यमिति पदप्रयोगस्य संगतिः, अनुबंध चतुष्टय निरूपणम्। लघुशब्देन्दु शेखरः नागेशेन प्रणीतः। लघुशब्देन्दुशेखरः भवति सिद्धान्तकौमुदी ग्रन्थस्य टीका। सिद्धान्तकौमुदी ग्रन्थः भट्टोजीदीक्षितेन विरचितः। भट्टोजीदीक्षितः महान् वैयाकरणः आसीत्। पूर्वम् अष्टाध्यायिक्रमेण पठनं पाठनम् आसीत्। महाभाष्यम् अपि अष्टाध्यायिक्रमेण विरचितम्। काशिकावृत्ति अपि अष्टाध्यायिक्रमम् अनुसृत्य विरचिता। इयं परंपरा बहुकालं यावत् प्रचलिता आसीत्। किन्तु यदा पठनपाठने क्लिष्टं जातं, संक्षेपरुचयः छात्राः सञ्जाताः, व्याकरणशास्त्रं प्रति यदा छात्राणां भीतिः संजाता, तदा प्रक्रियाक्रमस्य प्रारंभः जातः। धर्मकीर्तिः प्रक्रियाकौमुदीकारः, रूपावतारकारः सर्वे प्रक्रियाक्रमम् आश्रित्य ग्रंथं विरचितवन्तः। परन्तु तेषां सर्वेषां ग्रंथानां प्रसिद्धिः न जाता। एवं च रूपावतारादिषु ग्रंथेषु सर्वेषां पाणिनिसूत्राणां व्याख्यानं नोपलब्धम्। प्रक्रियाकौमुद्याम् अपि एतादृशी स्थितिः आसीत्। एतत् सर्वम् अभिलक्ष्य भट्टोजीदीक्षितेन सिद्धान्तकौमुदी ग्रन्थः विरचितः, किन्तु प्रक्रियाक्रमम् आश्रित्य। नूतनं परिवर्तनम् अपि तैः कृतम्। एवं च सिद्धान्तकौमुद्यां सर्वेषां पाणिनिसूत्राणां व्याख्यानं दीक्षितेन कृतम्। अतएव तत्र सिद्धान्तकौमुदी ग्रन्थस्य आदौ मंगलाचरणं निबद्धं दीक्षितेन। तस्य
मंगलाचरणस्य व्याख्यानं नागेशेन विहितम्। शुभकर्मणः प्रारंभे मंगलाचरणं भवति अस्माकं परंपरा। ग्रंथस्य निर्विघ्नेन परिसमाप्त्यर्थं मंगलाचरणं क्रियते। बृहदिरादैच सूत्रे भाष्यकारो ब्रवीति यत् मंगलादीनि मंगलमध्यानि मंगलान्तानि शास्त्राणि प्रथन्ते वीरपुरुषाणि भवन्ति आयुष्मत्पुरुषाणि च अध्येतारश्च बुद्धियुक्ता यथा स्युः। अर्थात यस्य ग्रंथस्य आदौ मध्ये अन्ते च मंगलाचरणं क्रियते तस्य ग्रंथस्य प्रसिद्धिः ख्यातिः वृद्धिश्च भवति। अध्येतारः बुद्धियुक्ताः भवन्ति। अतएव पाणिनिना मंगलार्थः वृद्धिशब्दः आदितः प्रयुक्तः। इमां परंपराम् अनुसृत्य भट्टोजीदीक्षितेन सिद्धान्तकौमुदी ग्रंथस्य प्रारंभे मंगलाचरणं कृतम्। अस्य मंगलाचरणस्य व्याख्यान प्रसंगे नागेशेन मंगलाचरणस्य हेतुत्वं प्रदर्शितम्। तयथा ग्रंथ समाप्ति ग्रंथ प्रचारादि प्रतिबंधक दूरित प्रशमाय समुचित ऋषित्रय नमस्कार रूपं मंगलमाचरन् शिष्य शिक्षायै व्याख्यातृ-श्रोतॄणाम् अनुसंगतः मंगलाय च निबध्नाति। अस्य यमाशयः प्रारब्धस्य ग्रंथस्य समाप्त्यर्थं ग्रंथस्य प्रचारार्थं प्रतिबंधकानि यानि दुरितानि नाम पापानि सन्ति तेषां शान्तये समुचितं नाम योग्यं ऋषित्रय नमस्कार रूपं मंगलम समाचरितम्। पाणिनि कात्यायन पतंजलिनां व्याकरणशास्त्रस्य प्रवर्तकत्वात् ऋषित्रय प्रमाणस्य समुचितत्वं बोध्यम्। सूत्रकारः पाणिनिः, वार्तिककारः कात्यायनः, भाष्यकारः पतंजलिः। त्रिमुनि व्याकरणम् इति प्रसिद्धिः वर्तते। अतएव तत्र समुचितत्वं बोध्यम्। यदि ग्रंथनिर्माणस्य प्रारंभे मंगलं करणीयं तर्हि दर्भपवित्रपाणिः प्राङ्मुखम् उपविश्य शुचावकाशे भगवतः प्रार्थनां कृत्वा शास्त्राणि विरचयेत्। किमर्थं ग्रंथे लिखति इति अस्माकं मनसि जिज्ञासा उदेति। उपविश्य भगवतः स्मरणं विधाय प्रार्थनां कृत्वा ग्रंथस्य प्रणयनं कर्तव्यम्। ग्रंथे कथम् उल्लेखः इति जिज्ञासा उदेति। अतएव अस्याः जिज्ञासायाः निराकरणाय नागेशः कथयति यत् शिष्यशिक्षायै शिष्याः अपि एवं कुर्युः इति ज्ञापना व्याख्यातृ-श्रोतॄणां च अनुसंगतः मंगलाय ग्रंथे निबध्नाति ग्रंथ घटके करोति इति नागेशः कथयति। यदि ग्रंथस्य निर्माण समये
मंगलाचरणं निबद्धं न स्यात् तर्हि इयं परंपरा अस्ति इति शिष्यानां ज्ञानं नैव स्यात्। यथा शिष्याः जानीयुः, शिष्याणां ज्ञानं भवेत्, तदर्थं ग्रंथघटके करोति मंगलाचरणम्। एवं यह अध्येता, यह अध्यापकः, यह व्याख्याता, यह श्रोता, तस्यापि मंगलम भविष्यति। तत्तु अनुसंगतः। अनुसंगः नाम किम्? अन्य फल इच्छया प्रवृत्तस्य यत्नं विना फलांतरेण संबंधः अनुसंगः। यथा आम्रफल इच्छया आम्रवृक्षः अस्माभिः समारोपितः, किंतु प्रयासं विनापि ग्रीष्मकाले छाया प्राप्तिः भवति। तत् उपलब्धिश्च अनुसंगतः जाता। एवमपि अत्र अनुसंगत व्याख्यातॄणां श्रोतॄणां च मंगलम भविष्यति। सिद्धांत कौमुदी ग्रंथस्य मंगलाचरणम् इत्थम् अस्ति। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरण सिद्धांत कौमुदीयं विरच्यते। त्रिविधेषु मंगलाचरणेषु इदं नमस्कारात्मकं मंगलाचरणम् तदुक्तिः परिभाव्य वैयाकरण सिद्धांत कौमुदीयं विरच्यते इति पद उपादानेन वस्तु निर्देशापि कृतः। अतः वस्तु निर्देशात्मकं मंगलम् अपि भवितुम् अर्हति। अस्य श्लोकस्य अन्वय प्रकारः एवं भवति। अन्वयः द्विविधः, दण्डान्वयः खण्डान्वयश्च। दण्डान्वयः एवं भवति। अत्र श्लोके कर्तृपदं नास्ति, कर्तृपदम् अस्ति। मया अथवा भट्टोजी दीक्षितेन मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च यं वैयाकरण सिद्धांत कौमुदी विरच्यते। तत्र खण्डान्वयः एवं भवति। क्रियापदम् अस्ति विरच्यते, तत्र कर्मवाच्य अस्ति। अतएव कर्ता कः? मया। केन विरच्यते इति प्रश्ने उत्तरम् आयाति मया विरच्यते। किं विरच्यते इति प्रश्ने कर्म आगच्छति। यं सिद्धांत कौमुदी विरच्यते। किं कृत्वा इति प्रश्ने मुनित्रयं नमस्कृत्य। पुनः किं कृत्वा? तदुक्तिः परिभाव्य च। पदानां परिचयः प्रस्तूयते। मया भट्टोजी दीक्षितेन इति तृतीयान्तं कर्तृपदम्, मुनित्रयं द्वितीयान्तं कर्मपदम्, नमस्कृत्य ल्यवन्तं क्रियापदम्। मुनित्रयं भवति नमस्कृत्य इत्यस्य कर्म। तदुक्तिः द्वितीया बहुवचनान्तं कर्मपदम्, परिभाव्य ल्यवन्तं क्रियापदम्। इयं भवति प्रथमान्तं सर्वनामपदं कर्मपदम्। वैयाकरण सिद्धांत कौमुदी मुख्यं कर्म, विरच्यते मुख्यं क्रियापदम्। इदं वाक्यं कर्मवाच्य अस्ति। मुनित्रयं
इति पदस्य अर्थः निर्णीयते। मंतारः वेदशास्त्रतत्त्व अवगन्तारः मुनयः मंधातोः मनेरुच्च इति उणादिसूत्रेण इन प्रत्यय त्रयो अवयवा यस्य इति विग्रहे संख्यायाः अवयवे तयप् इति सूत्रेण तयप् प्रत्ययः विहितः। ततः द्वित्रिभ्यां तयप्स्य अयज्वा इति सूत्रेण तयप् स्थाने अयजादीशो भवति। एवंच यस्यति च इति सूत्रे ईकारलोपे त्रयम् इति रूपं निष्पन्नम्। ततः मुनीनां त्रयम् इति विग्रहे षष्ठी तत्पुरुष समासे मुनित्रयम् इति रूपं सिद्ध्यति। अत्र मुनित्रयपदेन पाणिनि कात्यायन पतंजलिनां ग्रहणं भवति। नमस्कृत्य पदस्य अर्थः विवेच्यते। नमस् शब्दस्य ऊर्ज्यादित्वात् ऊर्ज्यादि चुयि डातश्च इति सूत्रेण गतिसंज्ञा विहिता। ततः क्रुधातोः समानकर्तृकयोः पूर्वकाले इति सूत्रेण क्वा प्रत्ययः। ततः कुगतिप्रादयः इति सूत्रेण तत्पुरुष समासे समासे अनन्यपूर्वे त्वा ल्यप् इति त्वा प्रत्ययस्य स्थाने ल्यवादेशो भवति। ततः तुगागमो भवति। तदनन्तरं नमस्कृत्य इति रूपं साधु भवति। नमस्कृत्य अर्थात् प्रणम्य इति अर्थः। तदुक्तिः इति द्वितीया बहुवचने वर्तते। तत्शब्दः बुद्धिस्थपदार्थं परामृश्यति। प्रकृते दीक्षितबुद्धिस्तत्वेन तत्पदेन प्राचीनाः परामृश्यन्ते। अतः तेषामुक्तयः इति विग्रहे षष्ठी तत्पुरुष समासे तदुक्तयः इति रूपं भवति। द्वितीया विभक्ति बहुवचने तदुक्तिः इति अर्थात् प्राचाम उक्तिः इत्यर्थः। तत्शब्दस्य अत्र प्रत्यासत्या च मुनित्रयस्य ग्रहणं तथा च तस्य उक्तिः तदुक्तिः इति षष्ठी तत्पुरुष समासोऽपि भवति। तस्य नाम मुनित्रयस्य उक्तयः इति विग्रहे कर्तृकर्मणः कृति इति सूत्रेण कर्मषष्ट्या तत्पुरुष समासः विधीयते। अतएव तदुक्तिः इति पदेन समासद्वयं भवितुम् अर्हति। तेषाम् उक्तिः तदुक्तिः तस्य उक्तिः तदुक्तिश्च। परिभाव्य शब्दस्य अर्थः भवति परिपूर्वकात् भूधातोः स्वार्थिकार्थे णिच् प्रत्यये परिभावी इति स्थिते क्वा प्रत्यये समासे तस्य स्थाने ल्यवादेशे परिभाव्य इति पदं सिद्धम्। परिभाव्य पदस्य अर्थो भवति तिरस्कृत्य अर्थात् प्राचामुक्तिः तिरस्कृत्य परिभावः तिरस्क्रिया इति अमरकोशवचनात् परिपूर्वकात् भूधातोः
घय प्रत्यय निष्पन्नस्य परिभाव्य शब्दस्य तिरस्कारार्थकत्वं प्रतीयते। परिभाव्य शब्दस्य अर्थो भवति विचार्य इति। अस्य शब्दस्य अर्थद्वयम् अस्ति। तिरस्कृत्य इति एकः अर्थः, विचार्य इति अपरः अर्थः। यदि तिरस्कृत्य अर्थः तर्हि प्राचामुक्तिः तिरस्कृत्य, यदि विचार्य इति अर्थः स्वीक्रियते तर्हि मुनित्रयस्य उक्तिः विचार्य इति अर्थः। अत्र तिरस्कारार्थकस्यापि धातोः विचारार्थे पर्यवसानं भवितुम् अर्हति। अत्र प्रश्नः भवति, सर्वेषां मनसि शङ्का आगच्छति, एकस्य परिभाव्य शब्दस्य कथं विरुद्धार्थद्वयं भवति, तिरस्कृत्य विचार्यापि। एवं चिन्ता मास्तु, तिरस्कारार्थकस्यापि धातोः विचारार्थे प्रयोगः भवति। यतोहि धातूनाम् अनेके अर्थाः सन्ति। यस्मिन् अर्थे यो धातुः निर्दिष्टः स एव तस्यार्थः इति वक्तुं न शक्यते। किं प्रमाणम्? एतदर्थे पाणिनिसूत्रमेव प्रमाणम्। पाणिनिना परौ भुवो अवज्ञाने इति सूत्रं प्रणीतम्। तत्र अवज्ञाने इति पदस्य उपादानं कृतम्। अत्र अवज्ञाने इति पदग्रहणम् अत्रार्थे प्रमाणं भवति। यदि धातोः एकः एव अर्थः स्यात् तर्हि सूत्रे अवज्ञानग्रहणं व्यर्थं स्यात्। परौ भुवः इत्येव सूत्रं करणीयं, तर्हि लक्ष्यसिद्धिः भविष्यति। अवज्ञाने इति पदग्रहणेन अनुमीयते यत् अस्य अन्योपि अर्थः वर्तते। अतएव केवलम् अवज्ञाने अर्थे एव प्रत्ययः इति पाणिनिना सूचितः। अनेन सूत्रेण अवज्ञाने अर्थे वर्तमानात् परिपूर्वकभूधातोः घय प्रत्ययो विधीयते। यदि परिपूर्वकभूधातुः सर्वदा तिरस्कारार्थे नियतः तदा सूत्रे अवज्ञानग्रहणं विफलम्। तेन धातूनाम् अनेकार्थत्वं परिकल्प्यते। तिरस्कारार्थकत्वेन विवक्षितस्य धातोः विचारार्थकत्वे किमपि बाधकं नास्ति। परिभाव्य शब्दम् आवृत्य तिरस्कृत्य विचार्य च इति अर्थद्वयं स्वीकृतम्। प्राचामुक्तिः तिरस्कृत्य इत्यर्थकरणेन प्राचीन उक्तिखण्डनद्वारा प्राचीनग्रन्थैः अस्य सिद्धान्तकौमुदी ग्रन्थस्य अगतार्थता सूचिता। मुनित्रयस्य उक्तिः विचार्य इति अर्थकरणेन मुनित्रयोक्ति विचारपूर्वकत्वात् अस्य ग्रन्थस्य प्रामाणिकत्वं ध्वनितं। वैयाकरण सिद्धांत कौमुदी इति पदस्य अर्थः निर्णीयते। व्याक्रियन्ते व्युत्पाद्यन्ते शब्दः अनेन इति व्याकरणम्। व्याकरणम् अधीयते विदन्ति वा इति वैयाकरणाः। वैयाकरणानां सिद्धान्तः वैयाकरण सिद्धान्तः। कः सिद्धान्तः? सिद्धांत शब्दस्य को अर्थः? न्यायसूत्रे उक्तम् अस्ति, वादी प्रतिवादिभ्यां निर्णीतो अर्थः सिद्धान्तः
सिद्धाः प्रमाणे हि निर्णीताः ते अन्ताः अर्थाः सिद्धान्ताः। अर्थात प्रमाणतः निर्णीताः सिद्धान्ताः। अथवा सिद्धः नाम निष्पन्नः, सिद्धः अन्तः सिद्धान्तः, निश्चयः येषाम् अर्थानां ते सिद्धान्ताः नाम निश्चितार्थः। वैयाकरण सिद्धान्तानां कौमुदी, वैयाकरण सिद्धांत कौमुदी। वैयाकरणानां निर्णीत विषयाणां प्रकाशिका भवति सिद्धांत कौमुदी पदस्य अर्थः। कुम पृथिवीं मोदयति हर्षयति इति अर्थे कुमुद शब्दः निष्पन्नः। अथवा कौ पृथिव्यां मोदन्ते जनाः यस्मात् इति कौमुदः। कुमुदस्य वा यम् इति कौमुदी। कौमुदी शब्दस्य अर्थो भवति चंद्रिका योत्स्ना च। अत्र सिद्धांत कौमुदी पदे कौमुदी पदम स्वसदृशे ग्रंथे लाक्षणिकम्। अत्र त्रयः सादृश्य प्रयोजक धर्माः सन्ति। एकः धर्मः प्रकाशकत्वं, द्वितीयः धर्मः आह्लादकत्वं, तृतीयः धर्मः तापसामकत्वं। चंद्रिका यथा घटपटादीन् वस्तूनि प्रकाशयति, चंद्रिका यथा रविकिरण तप्तान् जनान् वृक्षादीनि च आह्लादयति, तथैव अयं ग्रंथः भाष्यादि दुरूह ग्रंथ रहस्यान् अवगमने आह्लादयति। चंद्रिका यथा तापं शामयति, तथैव ग्रंथोऽयं तापं शामयति। अतएव नागेशेन प्रोक्तं सिद्धांत प्रकाशकत्वेन अति दुरूह ग्रंथांतरेभ्यः सिद्धांत ज्ञाने जायमानस्य क्लेश रूप संतापस्य सामकत्वेन च कौमुदी सादृश्यम्। अर्थात सिद्धांतस्य निर्णीतार्थस्य प्रकाशकत्वेन नाम बोधकत्वेन अति दुरूहाणि दुर्बोधानि यानि ग्रंथांतराणि महाभाष्यादीनि अन्य पुस्तकानि तेभ्यः निर्णीतार्थबोधे जायमानस्य नाम अनुभूयमानस्य क्लेश रूप संतापस्य दुःखस्य सामकत्वेन निवारकत्वेन कौमुद्या चंद्रिकया सह सिद्धांत कौमुद्याः सादृश्यं साम्यम् अस्ति। अतएव वैयाकरण सिद्धांत कौमुदी इति नाम वर्तते अस्य ग्रंथस्य। मुनित्रयम् इत्यत्र कथं द्वितीया विभक्तिः इति प्रश्नः समुदेति। मंगल श्लोके मुनित्रयं नमस्कृत्य इति लिखितम् अस्ति। अत्र नमः पदार्थेन सह मुनित्रयस्य अन्वयात् नमः स्वस्ति स्वाहा स्वधा अलम वसर्जोगाच्च इति सूत्रेण मुनित्रय शब्दे चतुर्थी विभक्ति ही स्यात्। अतः द्वितीया विभक्तेः प्रयोगः कथं कृतः लिखितेन इति अस्माकं मनसि शंका जागर्ति। अस्याः शंकायाः
समाधानं नागेशेन विहितं यत् कारक विभक्तेः बलवत्वात् इति, अर्थात उपपद विभक्तेः कारक विभक्तिः बलीयसी इति एका परिभाषा वर्तते। अनया परिभाषया कारक विभक्तेः बलवत्वात् द्वितीया विभक्ति भवति। क्रियानिष्ठ विशेष्यता निरूपित क्रियाकारक भाव संबंधावच्छिन्न प्रकारता प्रयोजिका विभक्ति कारक विभक्ति इति अभिधीयते। अथवा कारकाधिकारे विधीयमाना विभक्ति कारक विभक्ति, समीपस्थ पदनिमित्तिका विभक्ति उपपद विभक्ति। अत्र नमः पद योगे विहिता चतुर्थी विभक्ति कारक विभक्ति। अतः अनया परिभाषया द्वितीया विभक्तेः बलवत्वात् मुनित्रयं नमस्कृत्य इति प्रयोगः समीचीनः। नमो बरीवश्चित्तंगः क्यचिति सूत्रे भाष्ये नमस्यति देवान् इत्यत्र चतुर्थीम् आशंक्य उपपद विभक्तेः इति परिभाषया भाष्येऽपि समाहितम्। अतः एतादृशः प्रयोगः सर्वदा युक्तः एव। मंगलश्लोके सिद्धांत कौमुदी इयं विरच्यते इति लिखितम् अस्ति। अत्र इयम् इति पदप्रयोगस्य संगतिः अस्ति न वा इति प्रश्नः आगच्छति। यतोहि तत्र उक्तम् अस्ति इदमस्तु सन्निकृष्णं समीपतरवर्ती चैतदो रूपम असदस्तु विप्रकृष्टं तदिति परोक्षे बीजानीयात् इति नियमो वर्तते। इदं शब्दः सन्निकृष्टार्थबोधकः, अर्थात यदवस्तु समक्षम उपस्थितं वर्तते इयं ते अंगुल निर्देशेन दर्शयितुं शक्यते तद अभिन्नस्य इदं शब्दस्य प्रयोगः कर्तव्यः। परन्तु मंगलाचरण समये कौमुदी ग्रंथस्य निष्पत्तिः एव नैव जाता। अनिष्पत्तेः कौमुदीयम् इति इदं पदेन अभिधानं कृतं लिखितेन इति शंका उदेति। अस्याः शंकायाः समाधानार्थं भाविनोऽपि बुद्ध्या विषयीकरणात् इयम् इति निर्देशः नागेशेन समाहितम्। अर्थात भाविनोऽपि सिद्धांत कौमुदी ग्रंथस्य दीक्षित बुद्धिस्तत्वेन इयमिति निर्देशः कृतः। यद्यपि सिद्धांत कौमुद्याः बाह्य सत्ता नास्ति, बाह्य सत्तायाः विरहे अपि बुद्धि सन्निविष्टायाः तस्याः अंतः सत्तामाश्रित्य इयमिति प्रयोगः दीक्षितेन विहितः। अर्थः द्विविधः भवति, बाह्यार्थः बौद्धार्थश्च। वैयाकरणैः बौद्धार्थः स्वीकृतः। यदि बौद्धार्थः न स्वीक्रियेत तर्हि एष बन्ध्या सुतो जाति खपुष्प कृतशेखरः येषां वाक्यानाम् अर्थबोधः नैव जातः। यदि अर्थबोधः नैव भवति तर्हि एष बन्ध्या सुतो जाति इति वाक्यश्रवणेन कथम् उपहासः भवति। अतएव एष बन्ध्या सुतो जाति
इत्यादि वाक्यजनीय बोधानुभवस्य संगति स्यात् बौद्धार्थ स्वीकारात् एव। अतएव यद्यपि सिद्धांत कौमुदी ग्रंथस्य बाह्य सत्ता नास्ति तथापि दीक्षित बुद्धौ वर्तते एव। अतएव यम इति निर्देशः समीचीनः। अत्र अनुबंध चतुष्टय निरूप्यते। संबंधश्च अधिकारी च विषयश्च प्रयोजनं विनानुबंधं ग्रंथादौ मंगलम न प्रशस्यते इति बृद्धोक्त्या ग्रंथादौ शस्त्र प्रवृत्तये प्रयोजनादि अनुबंध चतुष्टयं वर्तते। अत्र ग्रंथे वैयाकरण सिद्धान्तः विषयः तज्जिज्ञासुः अधिकारी सिद्धांत ज्ञानम प्रयोजनम साध्य साधन भाव संबंध अथवा प्रतिपाद्य प्रतिपादक भाव संबंध। एवं प्रकारेण सिद्धांत कौमुदी ग्रंथे विद्यमानः यः मंगल श्लोकः तस्य श्लोकस्य व्याख्यानं जातं तस्य यः पाठ्यांश संग्रह भवति अधुना निरूप्यते उपस्थाप्यते। ग्रंथस्य निर्विघ्नेन परिसमाप्त्यर्थं मंगलम आचरितम् अथवा मंगलाचरणं क्रियते इति शिष्ट परंपरा वर्तते। शिष्य शिक्षायै व्याख्यातॄणां श्रोतॄणां च मंगलाय मंगलाचरणं शास्त्रे निबध्नाति। त्रिविधेषु मंगलाचरणेषु इदं नमस्कारात्मकं मंगलाचरणम्। अत्र श्लोके मया भट्टोजि दीक्षितेन इति कर्तृपदम् ऊह्यम् अस्ति। मुनित्रयमित्यत्र कारक विभक्तेः बलवत्वात् द्वितीया विभक्तिः। मुनित्रयमित्यत्र षष्ठी तत्पुरुष समासः। तदुक्ति इत्यत्र विग्रहद्वयं भवति। तस्य उक्तिः तदुक्तिः तेषां मुक्तिः तदुक्तिः। तस्य उक्तिः नाम मुनित्रयस्य उक्तिः तेषां मुक्तिः नाम प्राचा मुक्तिः इति अर्थद्वयं भवति। विचार्य तिरस्कृत्य इति परिभाव्य शब्दस्यापि अर्थद्वयं वर्तते। मुनित्रयस्य उक्तिः विचार्य प्राचा मुक्तिः तिरस्कृत्य इति अर्थः करणीयः। धातूनाम् अनेकार्थत्वात् तिरस्कारार्थकत्वेन विवक्षितस्य धातोः विचारार्थकत्वे बाधकत्वं नास्ति। कौमुदी पदं स्वसदृशे ग्रंथे लक्षणिकम्। अत्र व्याख्यानं सम्पन्नम्।